श्रीगुरुभ्यो नमः। अधिकरणं तु समाप्तं, वाक्यान्वयाधिकरणम्। अत्र इदमेकं वक्तव्यमिति चिन्तितं। तत्र परमप्रेमास्पदत्वम् आनन्दरूपत्वे लिङ्गं। परमप्रेम इत्यस्य निरुपाधिकं प्रेम इत्यर्थः। निरुपाधिकप्रेमविषयत्वं सुखस्यैव दृष्टम्, आनन्दस्यैव दृष्टं लोके इति कृत्वा यस्मिन् निरुपाधिकप्रेमविषयत्वं प्रतीयते तस्य आनन्दरूपत्वं वक्तव्यम् इति स्थिते लोके आत्मनः आनन्दरूपत्वं लभ्यते इति वक्तुं यद्यपि श्रुतिरुदाह्रियते तथापि लोके शुद्धस्य आत्मनः परमप्रेमास्पदत्वं न अनुभवसिद्धं, किन्तु विशिष्टस्य अहमर्थस्यैव अहङ्कारस्य अहंपदार्थस्य परमप्रेमास्पदत्वं दृष्टं। तथा च तस्यैव आनन्दरूपत्वम् अनेन लिङ्गेन सिद्ध्यति, न तु शुद्धस्य इति भाति। परन्तु तथा न। शुद्धस्य परमप्रेमा शुद्धस्य द्रष्टव्यत्वोपदेशः अत्र वक्तव्यः। शुद्धस्य परमात्मनः अयं द्रष्टव्यत्वोपदेशः। तत्र उपोद्बलकतया इदमुक्तं, न वा अरे सर्वस्य कामाय सर्वं प्रियं भवति आत्मनस्तु कामाय इति। आत्मा वा अरे द्रष्टव्यः इत्युक्ते द्रष्टव्यत्वं कस्य युज्यते इति चेत् एतावत्पर्यन्तं यन्न दृष्टम् इतः परं साक्षात् कर्तव्यः वर्तते। शुद्धरूपेण साक्षात् कर्तव्यः अस्ति परमात्मा शुद्धचैतन्यं। तस्यैव द्रष्टव्यत्वम् उपदेष्टव्यम्। अहङ्कारस्य तु दृष्टत्वात् द्रष्टव्यत्वं नास्ति। कथञ्चित् शरीरात्मतादात्म्येपि तत् युक्त्या वारयितुं शक्यते। शरीरातिरिक्तं नाम शरीरत्रयातिरिक्तं चेत् शुद्धमेव तद् भविष्यति। स्थूलशरीरातिरेकस्तु तत्र तस्य उपनिषदैकवेद्यः नास्ति। स्थूलशरीरातिरिक्तं एवं स्थूलशरीरातिरिक्तः कश्चन आत्मा वर्तते इति स एव द्रष्टव्यः इति नैयायिकाद्यभिमतः कर्ता भोक्ता स्थूलशरीरात्यतिरिक्तः स एव अत्र द्रष्टव्यत्वेन उपदिश्यते इति तु न वक्तुं शक्यं, यतः तस्य अनुमानादिसिद्धत्वात्। महता यत्नेन श्रुतिः तद्बोधयितुमेव प्रवृत्ता इति न वक्तुं शक्यते। तर्हि तस्यापि अनुमानादिप्रमाणेन दृष्टत्वाविशेषात् द्रष्टव्यत्वं कस्य परिशिष्यते? शुद्धस्य परिशिष्यते। परन्तु शुद्धस्य परमप्रेमास्पदत्वं न अनुभवसिद्धम् इति चेत् मास्तु। शुद्धस्य तदेव परमप्रेमास्पदत्वेन कश्चित् पदार्थः प्रतीयते इति तु अनुभवसिद्धं खलु। तदादाय शुद्धस्य आनन्दरूपत्वं कथं समर्थनीयम् इति। लोकानुभवेन तु अहम् इति प्रतीयमानः पदार्थः परमप्रेमास्पदः इत्येव लोके सिद्ध्यति। उपनिषदैकवेद्यत्वं स्वीक्रियते वा आत्मनः? न स्वीक्रियते। अनुमानेनापि विषयीक्रियते इत्येव खलु। अनुमानेनैव आदौ, अनन्तरम् उपनिषदपि तत् प्रतिपादयति इत्येव। यथा साङ्ख्याः तथा तथैव। इदं च अहं पदार्थे प्रतीयमानं परमप्रेमास्पदत्वं शुद्धस्य लभ्यते। यतः तस्यापि अधिष्ठानभूतं शुद्धं यदि आनन्दरूपं न स्यात् तर्हि अहं पदार्थस्यापि आनन्दरूपता परमप्रेमास्पदत्वं न स्यात् इति। यतः वेदान्तप्रक्रिया इयं वर्तते। कश्चित् पदार्थः यदि इष्टत्वेन भाति तर्हि आनन्दांशे अध्यस्तत्वादेव, अधिष्ठानगत आनन्दांशे अध्यस्तत्वादेव घटादयोपि पदार्थाः इष्टाः भान्ति प्रतीयन्ते चेत् तस्य अधिष्ठानपदार्थः यः वर्तते तेन आनन्दत्वेन भवितव्यम्, आनन्दरूपेण भवितव्यम्। अधिष्ठानपदार्थः आनन्दरूपः स्यात्, अन्यथा अन्यत्रापि परमप्रेमास्पदत्वं न प्रतीयेत इति।
तद् अधिष्ठानपर्यन्तं किमर्थं गन्तव्यम् इत्युक्ते सुषुप्तौ व्यभिचारात् सुषुप्तौ अहं पदार्थो न प्रतीयते परन्तु निरतिशय आनन्दस्तु अनुभूयते निरतिशय आनन्दो नाम अन्य अनधीन आनन्दः अन्य अनधीन इच्छाविषयः आनन्दः अन्य अनधीन इच्छाविषयस्तु आनन्दः सुषुप्तौ अनुभवसिद्धः तत्र अहमर्थो नास्ति अहं पदार्थव्यभिचारेपि सुषुप्त्यवस्थायां अन्यानधीन इच्छा नाम अन्येच्छा अनधीन इच्छा विषयः एवं एवं तदेव घटादयस्तु अन्यार्थम् इष्यते आनन्दस्तु न अन्यार्थम् इति सुखेच्छा अधीन इच्छा विषयत्वं घटादि एवं सुखस्य तु तथा न इदमेव सुषुप्तौ तर्हि सौषुप्तः आनन्दः कस्य स्वरूपम् इति विचार्यमाणे सौषुप्तस्तु आनन्दस्तु अहमर्थस्य स्वरूपम् इति वक्तुं न शक्यते तत्र अहमर्थस्य बाधितत्वात् अहमिति अप्रतीयमानेपि सौषुप्तानन्दः निरतिशय प्रेमास्पदः तर्हि कः सः पदार्थः इति सुषुप्त्याद्यनुगतः कश्चित् पदार्थः वक्तव्यः तदेव तर्हि वेदान्तैकवेद्यं शुद्धं ब्रह्म इति सिद्ध्यति तर्हि शुद्धस्य ब्रह्मणः परमप्रेमास्पदत्वे वक्तव्ये अन्यस्य अहमर्थस्य कथं परमप्रेमास्पदत्वम् इत्युक्ते तत्र अध्यस्तत्वात् इति एवं रीत्या तत्र शुद्धस्य परमप्रेमास्पदत्वे शुद्धस्य आनन्दरूपत्वे अहमर्थस्य परमप्रेमास्पदत्वं लोके उपपादनयोग्यं भवति इति लिङ्गं भवति तदा कश्चित् पृच्छेत् अहमर्थपर्यन्तं किमर्थं लोके यः कोऽपि पदार्थः पूर्वोक्तरीत्या इच्छाविषयः प्रतीयते तर्हि तत् आनन्दांशे अध्यस्तत्वादेव खलु तर्हि घटादौ तव या इच्छा जायते सापि तदधिष्ठानस्य तत्र आनन्दरूपत्वं गमयति वा न वा इत्युक्ते न गमयति यतोहि घटे तु इच्छाविषयत्वं वर्तते न तु परमप्रेमास्पदत्वम् अन्य अनधीन इच्छाविषयत्वं नास्ति किञ्चित् साधयति इति कृत्वा तत्र इच्छा इत्येव तर्हि अन्येच्छा अधीन इच्छाविषयत्वमेव घटादौ सिद्धमिति कृत्वा तदधिष्ठानमपि तादृशमेव स्यादित्येव गमयेत् तस्मात् अन्य अनधीन इच्छाविषयः कश्चित् पदार्थः वक्तव्यः स च अहं पदार्थ एव अपि च नाम आनन्दांशे अध्यासः अहं पदार्थस्यैव वर्तते तत्र अन्येच्छा अनधीन इच्छाविषयत्वं एव तत्र आनन्दरूपत्वं गमयति अन्यथा तु आनन्दरूपत्वं नापेक्षते आनन्दार्थमिदम् अहम् इच्छामि आनन्दार्थं यद्यपि अयं न आनन्दः घटस्तु न आनन्दः परन्तु घटेन मम आनन्दो भवति इति मत्वा अहं घटमिच्छामि इत्युक्ते इत्यपि सम्भवति एवञ्च अन्येच्छा अधीन इच्छाविषयत्वात् इच्छाविषयत्वमात्रं न आनन्दरूपतायाः लिङ्गं तस्मात् तादृशः कश्चित् पदार्थः लोके अन्वेष्टव्यः अस्ति अन्विष्यमाणे अस्ति अहं पदार्थः तादृशो वर्तते अन्येच्छा अनधीन इच्छाविषयः तर्हि कश्चित् पदार्थः लोके अनुभवसिद्धः खलु तथाविधः तर्हि तस्य तथाविधत्वं कुतः इत्युक्ते तदधिष्ठानस्य आनन्दरूपत्वात् इति सुषुप्त्यादि साधारण्येन परीक्षायां सत्यां लभ्यते श्रुत्यनुसारेण च श्रुत्यनुगमाच्च इत्युच्यते खलु श्रुतिरपि ब्रह्मणः आनन्दरूपताम् उपदिशति तच्च अनया युक्त्या सङ्गमयितुं शक्यते इति अपरश्च विशेषः अहं घटादयः पदार्थास्तु कदाचित् इष्टाः भवन्ति कदाचित् अनिष्टाश्च भवन्ति यदा अनिष्टत्वेन प्रतीयते तदा आनन्दांशे तस्य अध्यासो नास्ति इति अवगन्तव्यं तावदेव आरोपानुसारेण निमित्तकल्पनं न हि निमित्तमस्ति इति आरोपः इत्युक्तं परिभाषायाम् इदानीं घटादीनाम् आनन्दांशे अध्यासः नैव भवति खलु भवति यतोहि यत्र अन्यानधीन इच्छाविषय नाम अन्यानधीन इच्छाविषयत्वं यत्र यत्र तत्रैव आनन्दांशे अध्यासः एवं न इच्छाविषयत्वमात्रेण आनन्दांशे अध्यासो वर्तव्यः आनन्दांशे अध्यासो वर्तते चेदेव सः इच्छाविषयः तत्र अन्य अधीनत्वम् अन्य अनधीनत्वम् इति अंशद्वयं नावश्यकम् इच्छाविषयत्वं वक्तुम् आनन्दांशे अध्यासः अपेक्षते इति
यद्यपि अन्य अनधीन इच्छा विषयीभूत आत्मन्येव घटस्य अध्यासः तथापि तादृश पदार्थं नाम आत्मानं न गमयति इति तावदेव खलु। तत्र एवमस्ति भोः आत्मनि अध्यासस्तु वक्तव्यः इति सिद्धम्। एवम् आत्मस्वरूपः स च आत्मा आनन्दस्वरूपः एव। स्वरूपः इत्युक्ते अन्येच्छा अनधीन इच्छा विषयीभूतः आनन्द एव तत्र आत्मनः स्वरूपम्। एवं तत्रैव घटस्यापि अध्यासः यथा अहं पदार्थस्य सत्यं तथा घटस्यापि अध्यासः तथा चेत् घटोपि अन्येच्छा अनधीन इच्छा विषयः प्रतीयेत इति तु न आपादयितुं शक्यते। लोके तथा अनुभवो नास्ति तावदेव। एवञ्च अधिष्ठानगतः अंशः तथैव आरोप्य भासते इति अपेक्षा नास्ति, परन्तु कदाचित् तथैव भासितुमपि अर्हति। तत् तथा लोके अनुभूयते वा न अनुभूयते वा इति अस्माभिरेव परीक्षणीयम्। इच्छाविषयत्वं वक्तव्यं चेत् आनन्दसम्बन्धस्तु अपेक्षते इति तु सम्मतम्। इच्छाविषयत्वम् आनन्दसम्बन्धं विना न शक्यते इति स्थिते अधिष्ठानानन्दांशे अध्यास एव तत्र कारणं वक्तव्यम्। अधिष्ठानभूतस्य आनन्दस्य स्वभावस्तु यद्यपि अन्यः तथापि तत्र अध्यासवशात् घटे भासमानस्तु अन्यः तदस्तु। इदानीं किम् अपरिच्छिन्ने आत्मनि अध्यस्तन्तु परिच्छिन्नं कदाचित् प्रतीयते, परिच्छिन्नं प्रतीयते खलु। तद् ईषत् अध्यासकृतं वैलक्षण्यं भवतु, तथापि इष्टत्वेन प्रतीयते इत्यस्य निमित्तम् अन्यं न अन्वेषणीयम्। आनन्दांशे अध्यास एव इति वक्तव्यमिति। तथापि घटानुभवमादाय अधिष्ठानस्य आनन्दस्वरूपत्वं निश्चेतुं न शक्यते। न शक्यते, न शक्यते, अवश्यं न शक्यते, अवश्यं न शक्यते। अतः लिङ्गं न भवति। एवं न भवति। अपि च पूर्वोक्तरीत्या घटस्तु कदाचित् अनिष्टोऽप्यस्ति। तथा च किं जातं, नियमेन घटादेः पदार्थस्य आनन्दांशे अध्यासः इति नास्ति। यदा अनिष्टत्वेन प्रतीयते तदा आनन्दांशे अध्यासस्य कल्पकं नास्ति, परिभाषायाम् उक्तं। तर्हि यदा इष्टत्वेन प्रतीयते तदा इति वक्तव्यं। सर्वदा इष्टत्वेनैव प्रतीयते इति कश्चित् पदार्थः अस्ति वा इत्युक्ते अस्ति, अहं पदार्थः एव, अन्यः कोऽपि नास्ति। अहम् इति पदार्थः प्रतीयमानः निरुपाधिकप्रेमास्पदत्वेनैव प्रतीयते, अनिष्टत्वेन न प्रतीयते। अहमेव मम न इष्टः इत्यादि, मां प्रत्येव मम द्वेषो वर्तते इत्यादिकं केचित् वदन्ति। सर्वम् आलङ्कारिकप्रयोगः तावदेव। तत् सर्वं केवलं कौतुकार्थम् उच्यते इत्येव। वस्तुगत्या एवं न भवति। मां प्रत्येव मम द्वेषो जातः इत्येवम् औपचारिकप्रयोगाः लोके भवन्ति। इत्युक्ते ममैव प्रतिकूलं मया आचरितम् इत्यादि अभिप्रायेण प्रतिकूलमिति मत्वा न अनुकूलमिति मत्वा एव क्रियते। फलं यदा दृश्यते तदानीं प्रतिकूलं जातमिति कृत्वा जनाः तथा वदन्ति। स सर्वोपि औपचारिकप्रयोगः। अहं कदापि मम अनिष्टो भवितुं नार्हामि इत्येव वस्तुस्थितिः। दुष्टोपि अहं मम अनिष्टो भवितुं नार्हामि, मम अपेक्षया अन्यः मम इष्टः इति न भवति। एतत्तु केवलं कल्पनया उपचारेण लोके वदन्ति, तथा न भवति। वस्तुगत्या नैव भवितुमर्हति इति स्थितिः। एवं वदन्ति खलु, मम विषये ममैव जुगुप्सा वर्तते इति। सत्यं, तत् मम विषये न, मम विषये इत्यस्य अर्थः कः, मया यत्किञ्चित् अनिष्टं कृतं तत् यदा कृतं तदानीं मम अनुकूलमिति मत्वा कृतं, तदेव मया उक्तं। पर्यवसानं यदा दृश्यते तदानीं मम प्रतिकूलं दृश्यते। एवं विधम् आचरणं कृतवतः मम विषये मम जुगुप्सा जायते इत्युक्ते कोऽर्थः, पर्यवसानं तु तादृश आचरणे जुगुप्सा जायते इत्येव। तादृश आचरणं मम जुगुप्सावहं जातम् इत्येव, मया तथा न कर्तव्यमासीत् इति चिन्तनमपि मां प्रति अहम् अत्यन्तम् इष्टः इति कृत्वैव। अन्यथा अन्यः यथा मया उपेक्ष्यते तद्वत् उपेक्ष्येत खलु। तत्र केचित् अत्यन्तखेदवशात् प्राणत्यागं कुर्वन्ति। तदपि कुतः कुर्वन्ति इत्युक्ते अहमर्थस्य परमप्रेमास्पदत्वादेव। स्थूलशरीरमपि बहिर्भूतम्। इदं स्थूलशरीरम् उपेक्ष्यापि मम मानं रक्षिष्यामि इति। मम इत्यस्य अर्थः कः, स्थूलशरीरं परित्यज्य अहम् इति कश्चित् पदार्थः तस्य प्रतीयते। अस्यापि शरीरस्य नियन्ता स्वामी, सः रक्षणीयः भोक्ता इत्येव। इदं स्थूलशरीरं परित्यज्यापि मम मानं रक्षामि इति केचित् प्राणत्यागं कुर्वन्ति इत्यस्यापि कः अर्थः, अहमर्थः तदपेक्षया परमप्रेमास्पदः इत्येव। एवञ्च इदं सर्वं यदा उपपादनीयं तर्हि
अहमर्थस्य नियमेन परमप्रेमास्पदत्वं लोके अनुभवसिद्धं तस्मात् नियमेन तस्य आनन्दस्वरूपत्वं गम्यते तत् सत्यं परन्तु सुषुप्तदशां यदा पश्यामः तदा तद्विनापि आनन्दस्वरूपं किञ्चित् अनुभूयते तर्हि तस्यापि अधिष्ठानभूतम् अन्यत् किञ्चित् अस्ति इति लभ्यते एतावता अभ्यूहमात्रं श्रुतिस्तु साक्षात् वदति उपदिशति शुद्धचैतन्यम् आनन्दस्वरूपं ब्रह्म इति तदपि योजयित्वा यदा परिशील्यते तदा अस्यापि अधिष्ठानभूतं तत् आनन्दस्वरूपम् इति एवं शास्त्रार्थनिर्णयो भवति इति तस्मात् न वा अरे सर्वस्य कामाय सर्वमिदं प्रियं भवति आत्मनस्तु कामाय इत्युक्ते तस्यापि अधिष्ठानभूतं यद् आत्मतत्त्वं तत्पर्यन्तं गम्यते यद्यपि तत्र साक्षात् वाच्यार्थस्त्वयं न लभ्यते न वा अरे सर्वस्य कामाय सर्वमिदं प्रियं भवति किन्तु आत्मनस्तु इत्युक्ते स्वस्य इत्येव लभ्यते स्वस्य इत्युक्ते अहमर्थस्य इत्येव पङ्क्तितः तथैव लभ्यते अत एव वाक्यान्वयादिति सूत्रस्य व्याख्यानकाले उपक्रमस्तु दर्शितः भाष्यकारैः वाक्यान्वयो नाम उपक्रमोपसंहाराभ्यां निर्णयः इति उपक्रमस्तु दर्शितः अमृतत्वस्य नाशास्ति वित्तेन इति मैत्रेय्याः प्रश्नः मोक्षसाधनीभूतज्ञानविषयं पृच्छति इति मैत्रेय्याः उपक्रमः अनन्तरम् उपसंहारप्रदर्शनीयः खलु आत्मा वारे द्रष्टव्यः इति उपसंहारः इति नोक्तं यथा तत्र तु इदानीं तन् निर्णेतव्यमस्ति तत्तु पक्षगुक्षौ प्रविष्टं तत्र आत्मा कः उच्यते इति खलु विवादः तत्रैव अयमेव उपसंहारः इति न वक्तुं शक्यते तस्मात् तदपि तीर्त्वा अग्रे ब्रह्मतं परादात् योऽन्यत्रात्मनो ब्रह्मवेद इत्यादि एकविज्ञानेन सर्वविज्ञानप्रतिज्ञया उपसंहारात् इत्यादिकम् उक्तम् एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा तु ब्रह्म आदाय एव निरूपयितुं शक्यते न तु जीवस्वरूपम् आदाय इति स्थिते एवम् उपक्रमोपसंहाराभ्यां प्रकरणस्य ब्रह्मपरत्वे निर्णीते मध्ये द्रष्टव्यत्वेन श्रोतव्यत्वेन च उपदिश्यमानोऽपि परमात्मैव न तु जीवात्मा इत्युक्ते शुद्धं ब्रह्मैव न तु जीवात्मा इति निर्णयः आनीतः यतोहि साक्षात् तद्वाक्यं ब्रह्मपरम् इति झटिति निर्णयितुं न शक्यते स्वपरम् इत्येव स्वशब्दार्थस्तु वाच्यः अहं पदार्थ एव अहम् इति प्रतीयमानः विशिष्टः भोक्ता एव प्रतीयते यदा निर्णयस्तु भवति परमात्मपरमेव इदं प्रकरणमिति ततः परं तद्व्याख्यातुं शक्यते पूर्वोक्तरीत्या भोक्तुस्वरूपं इतः परं द्रष्टव्यं नास्ति सः दृष्ट एव अनुमानादिना गम्यते तस्मात् तस्यापि अधिष्ठानभूतम् आत्मतत्त्वम् अत्र गम्यते एतत् सर्वं निर्णीते प्रकरणतात्पर्ये वाक्यतात्पर्यं तत्र योजयितुं शक्यते श्रवणमननादि निधिध्यासनादि उपदेशोऽपि तदर्थमेव सङ्गच्छते इत्यादिकं सर्वं पश्चात् योज्यते इत्येव एवञ्च यथाश्रुतं यदा पश्यामः तदा परमप्रेमास्पदत्वेन अहम् इति प्रतीयमानः आत्मा एव आत्मशब्देन उक्तः इत्येव भाति इति तत् उपक्रमोपसंहाराभ्यां प्रकरणनिर्णयं कृत्वा व्याख्यातव्यमिति अत एव एवं अधिकरणं नीतम् इति अवगन्तव्यम् एतावदेव वक्तव्यमस्ति अन्ये मध्ये इदं विज्ञातारमरे केन विजानीयादिति तु कर्तृवचनेन शब्देन उपसंहारात् विज्ञानात्मन एव इदं द्रष्टव्यत्वम् इति तदपि काशकृत्स्नीयेनैव दर्शनेन परिहरणीयम् इत्यत्र एवकारः अवधारणं कृतः अस्ति अवधारणं कृतमस्ति तस्य कश्चित् अभिप्रायविशेषः अस्ति इति मया उक्तं तत्र अनन्तरं यदा तत्र दृश्यते तदा तत्र महान् विशेषः कोऽपि वक्तव्यः नास्ति प्रायेण ह्यः यावानंशः उक्तः तावानेव इति इत्येव भाति इत्येव अस्ति तत्र अन्यानि व्याख्यानानि मया न दृष्टानि इदानीं रत्नप्रभायां विद्यमानमेव पुनः वदामि एकवारम् आद्यमतद्वये सत्यभेदाङ्गीकारात् केनेत्याक्षेपो न युक्तः काशकृत्स्नस्य मते तु अत्यन्त अभेदात् विज्ञानस्य कारकाभावात् स युक्तः इति सूक्ष्मरूपेण तैः अभिप्रायः लिखितः किमस्ति विज्ञातारमरे केन विजानीयादित्ययम् आक्षेपः इदं मया ह्यः एव उक्तं विज्ञातारं केनापि
विज्ञातुं न शक्यते इति। अत्र केन इति करणे तृतीया, न तु कर्तरि। केन पुरुषेण केन अन्येन विजानीयात् इति न शक्यते खलु। अन्येन इति कर्तरिना अन्येन विज्ञायेत इति वक्तव्यं स्यात् तर्हि। विज्ञातारम् अन्येन विज्ञाता अन्येन कथं विज्ञायेत इति कर्मणि प्रयोगापत्तिः। अत्र कर्तरि प्रयोगः। विज्ञातारम् अरे केन करणेन अयं विजानीयात्, अयं पुरुषः। विज्ञातारं पदार्थं विज्ञातारं केन इत्युक्ते करणतृतीया सः। केन करणेन सः विज्ञातुं शक्नुयात्, न केनापि इति खलु वाक्यार्थः। तर्हि केनापि करणेन सः विज्ञातुम् अशक्यः इति तु किन्तु स्वयं प्रकाशः इति अभिप्रायः। तत्र इदं च दर्शनम्, इदं पदमिदानीं सर्वैरपि वादिभिः परमात्मपरतया योजनीयं। परमात्मपरतया नाम शुद्ध आत्मतत्त्वपरतया योजनीयमस्ति। एवं खलु। विज्ञानविषयत्वप्रतिषेधस्तु तस्यैव कर्तव्यः। इदं च कर्तव्यं चेत् तत् काशकृत्स्नीये मते नाम वस्तुगत्या अस्माकं यः वेदान्तसिद्धान्तः तस्य स्वीकारे एव शक्यते इति उच्यते। यतः आद्यमतद्वये सत्यभेद अङ्गीकारात्, भेदस्तु सत्यः इति स्वीकृतम्। उभयत्रापि भेदः सत्यः। विज्ञाता, अत्र विज्ञाता इति शब्देन त्रिजन्तशब्देन शुद्धः आत्मा निर्दिष्टः इति वक्तव्यं। तत् सर्वैरपि वक्तव्यं, न तु केवलं जीवात्मा इति। मतद्वयेपि भेदः सत्यः वा? मोक्षकाले भेदो नास्ति खलु। मोक्षकाले भेदो नास्ति, परन्तु भेदः सत्यः। भेदः असत्यः इति तेन नोक्तं। मोक्षकाले भेदो नास्ति तावदेव। इदानीं घटो नास्ति इत्युक्ते घटः मिथ्या इति भवति वा? पूर्वमासीत् नित्यः इति कथं? नित्यः इति मास्तु, सत्यः। अनित्यपदार्थस्य सत्यत्वं कथम् इति कोऽर्थः? घटः, नैयायिकं पृच्छतु, घटः मिथ्या वा? सत्यं भोः, अस्माकं रीत्या व्याप्तिरस्ति। यद्यत् अनित्यं तद् मिथ्या इति व्याप्तिरस्ति। तत् अनित्यत्वमेव मिथ्यात्वे प्रयोजकम् इति न। मिथ्यात्वे प्रयोजकम् अन्यदस्ति। मिथ्यात्वे अथवा तर्केण साधनीयं तद्। सामान्यरीत्या सामान्यशास्त्राभिप्रायेण न सिद्ध्यति किल। अनित्यत्वमेव मिथ्यात्वम् इति नास्ति। अनित्यं भवतु, मिथ्यात्वं मास्तु इति अप्रयोजकत्वमेव तिष्ठति। अनित्यं भवतु, तेन किम्? एतावत्पर्यन्तम् आसीत्, इदानीं नास्ति। एतावत्पर्यन्तं कथम् आसीत्? सत्य एव आसीत्। अप्रयोजकशङ्का अस्माभिः वारणीया इति बलात् वारणीया, न तु सामान्यतः आपाततः वारयितुं न शक्यते। तर्हि सामान्यतस्तु किं भवति? अनित्यम् इत्युक्ते अनित्यम्, एतावत्पर्यन्तम् आसीत्, इतः परं नास्ति, तावदेव। तर्हि अभेदस्तु एतावत्पर्यन्तं नासीत्, मोक्षकाले अस्ति। एतावत्पर्यन्तं भेद एव आसीत्। सः कीदृशः? सत्य एव भेदः इति वक्तव्यं। विज्ञाता इति शब्देन कः निर्देष्टव्यः? केवलं जीवात्मा न, किन्तु शुद्धः आत्मा इति च वक्तव्यं। शुद्धः आत्मा विज्ञानं खलु भवति। विज्ञाता इति कथम् इत्युक्ते पूर्वावस्थायां सः विज्ञाता आसीत् इति भूतपूर्वगत्या इति च उक्तम्। एवञ्च इदं सर्वं सम्मतं। भूतपूर्वगत्या तस्य विज्ञातृत्वमस्ति। इदानीं तु विज्ञानरूपत्वम् इति खलु आदाय वक्तव्यम्। एवञ्च विज्ञानरूपोऽपि विज्ञातृत्वेन निर्दिष्टः इति वक्तव्यम्। इदं वस्तुगत्या अयं विज्ञानरूपः इति यस्य मतं वर्तते, न तु विज्ञानवान् इति यस्य मतं, तेनैव इदं योजयितुं शक्यते इति। यस्तु भेदं सत्यं मन्यते तस्य तु भवतु विज्ञानमन्यत, विज्ञाता अन्यः। भेदस्य सत्यत्वस्वीकारे संसारदशायां भेदः खलु वर्तते, स च सत्यश्च भवति। तर्हि भवतु विज्ञाता अन्यः, विज्ञानमन्यत इति सत्य एव भेदः। यदि विज्ञानं विज्ञात्रपेक्षया अन्यत् स्यात् तर्हि तत् कारणजन्यमिति वक्तव्यं। तर्हि कारणजन्यत्वं कथं वारयितुं शक्यते?
इति अस्माकं रीत्या किं भवति विज्ञानम् अन्यत् इति संसारदशायां प्रतीयते स च भ्रमः भेदस्तु न सत्यः करणजन्यत्वं यत् प्रतीयते विज्ञानस्य सोऽपि भ्रमः वृत्तिमादाय विज्ञानस्य तु आत्मस्वरूपत्वेन करणजन्यत्वं वस्तुतो नास्ति इति पारमार्थिकसत्यम् अन्यत् वर्तते किञ्चित् तदादाय श्रुतिः योजयितुं शक्यते त्वया तु तत् योजयितुं न शक्यते इति यतः करणं कथं वारयितुं शक्यते भेदस्य सत्यत्वे विज्ञानम् अन्यत् भवतु तस्य उत्पत्तौ करणानि च भवन्तु तर्हि विज्ञानस्य अन्यत्वेन विज्ञातृविषयकविज्ञानं करणजन्यं कथं वारयितुं शक्यते किमर्थं वारणीयं तेन मतान्तरे इति कृत्वा विज्ञातारमरेकेन विजानीयात् विज्ञाता विज्ञातुं न शक्यते विज्ञाता करणजन्यविज्ञानस्य विषयो न भवति इति तु श्रुतेरभिप्रायः वाक्यार्थो योजयितुं न शक्यते इत्येव अन्यत् किमपि नास्ति तत्र अन्ये किमपि नास्ति न अनेके विषयाः अस्मिन् अधिकरणे चिन्तिताः सन्ति पश्चात् तत् इदानीम् अग्रे गच्छामः प्रकृत्यधिकरणम् प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् अनेकानि सूत्राणि सन्ति अत्र इदम् अधिकरणम् अभिन्ननिमित्तोपादानत्वसमर्थनाय आगतं ब्रह्मणः अभिन्ननिमित्तोपादानकारणत्वम् एतत् समर्थयितुम् आगतम् एतत् किमर्थं समर्थनीयं जन्माद्यधिकरणं वर्तते तत्र ब्रह्मलक्षणं यदुक्तं तद् अभिन्ननिमित्तोपादानकारणत्वरूपमेव इति तत्रैव समर्थितं पुनः किमर्थम् अधिकरणम् इति प्रष्टुं शक्यते तत्र उच्यते तथा न जन्मादिसूत्रं वस्तुगत्या ब्रह्मलक्षणपरं तावदेव खलु ब्रह्मलक्षणञ्च अभिन्ननिमित्तोपादान कारणत्वमादाय एव वक्तव्यम् इत्यपि सम्यगेव उक्तं च तथैव तत्रत्य श्रुतिरपि तथैव योजिता येन जातानि जीवन्ति प्रलयस्य यत्प्रयन्ति इति प्रलयाधारत्वेन उपादानत्वम् इत्यादिकं तत्रैव उच्यते अस्माभिः तथैव वक्तव्यमिति च प्रतीयते परन्तु एतत् सर्वं न समर्थितं तत् समर्थनं तस्य सूत्रस्य कृत्यं न एतदधिकरणसिद्धम् अभिन्ननिमित्तोपादानत्वम् आदाय लक्षणं कृतं तत्र सूत्रं च लक्षणतात्पर्यकं न तु अभिन्ननिमित्तोपादानत्वसमर्थनपरम् एवं खलु अन्यत्र समर्थितम् अभिन्ननिमित्तोपादानत्वम् आदाय लक्षणं क्रियते तच्च न समर्थितं तर्हि तदाक्षिप्य इदानीं समर्थनं कर्तव्यं यदत्र लक्षणं कृतम् अभिन्ननिमित्तोपादानत्वम् आदाय ब्रह्मणः जन्मादिकारणं ब्रह्म इति तत् कथं सङ्गच्छते इति न प्रष्टव्यं वा प्रष्टव्यं खलु तदर्थम् एकम् अधिकरणं न केवलं निमित्तत्वम् अपि च उपादानत्वमपि वक्तव्यम् अन्यथा तत्र किं निरङ्कुशं किम् अनन्तं ब्रह्मतत्त्वं न सिद्ध्यति अनन्तत्वं नैव उपपादयितुं शक्यते एवञ्च अनन्तत्व उपपादनाय अभिन्ननिमित्तोपादानकारणत्वम् अन्यैश्च प्रमाणैः उपादानत्वं वक्तव्यं विशिष्य तत्र निमित्तत्वविषये कलहो नास्ति ये जगत्कर्ता कश्चन अस्ति इति वदन्ति साङ्ख्यान् विहाय सर्वेपि वदन्ति आस्तिकाः मीमांसकान् अपि त्यजन्तु अन्ये सर्वे ईश्वरकारणवादिनः ईश्वरकारणवादिनः ये भवन्ति ते सर्वेपि ईश्वरस्य निमित्तकारणं तु स्वीकुर्वन्ति एव उपादानत्वे परं विवादः तस्मात् विशिष्य यदा समर्थनं कर्तव्यं तदानीमपि उपादानत्वमेव समर्थनीयं निमित्तत्वं तु न तत्र विवादग्रस्तं नास्ति विशिष्य श्रुतिमादाय यदा समर्थनं कर्तव्यं तदा उपादानत्वमेव समर्थनीयमिति कृत्वा विशिष्य उपादानत्वसमर्थने इदम् अधिकरणं व्यापृतम् इति सूत्रमपि तथैव अस्ति प्रकृतिश्च प्रकृतिशब्दः उपादानपरः न केवलं निमित्तम् इति च शब्देन निमित्तत्वं समुच्यते निमित्तत्वं तु पूर्वसिद्धं न विवादग्रस्तम् एवञ्च पूर्वसिद्धं निमित्तत्वम् आदाय प्रकृतिश्च
इति उपादानकारणं ब्रह्म अभ्युपगन्तव्यं निमित्तकारणञ्च इति सूत्रार्थः वर्णितः भाष्ये। पूर्वपक्षं कुर्मः। अत्र पूर्वपक्षं कृत्वा सिद्धान्तो वक्तव्यः खलु। यथा अभ्युदयहेतुत्वात् धर्मो जिज्ञास्यः एवं निःश्रेयसहेतुत्वात् ब्रह्म जिज्ञास्यमित्युक्तं। पश्यन्तु कस्मात् सङ्गतिः उच्यते? जन्माद्यधिकरणात् सङ्गतिः उच्यते। अन्यत् सर्वं गतम्। इदानीम् एतावत्पर्यन्तं मध्ये समन्वयप्रतिज्ञायाः उपपादनमासीत्। एवं कथमस्ति ग्रन्थक्रमः? तत्र वेदान्तप्रमेयानां क्रमेण वर्णनाय सूत्रभाष्यं न रचितमस्ति। सूत्रकारस्य अन्यथा वर्तते। अन्यथा नाम अस्माभिः यथा चिन्त्यते तथा न। लक्षणमुक्तं, प्रमाणमुक्तं, जगत्कारणं ब्रह्म वेदान्तैकवेद्यमित्युक्तं। कथम् अवगम्यते? समन्वयादित्युक्तं। समन्वयस्य आक्षेपे जाते समन्वयश्च प्रदर्शितः। समन्वयप्रतिज्ञामात्रेण न सिद्ध्यति किल। प्रतिज्ञायां कृतायां तत् प्रदर्शनीयं। तच्च प्रदर्शनं किमर्थं कृतम् इत्युक्ते न्यायव्युत्पादनार्थं। प्रदर्शितैः न्यायैः यदा वयं वेदान्तवाक्यानि पश्यामः तर्हि सर्वेषां वेदान्तवाक्यानां नित्यशुद्धबुद्धमुक्तस्वभावब्रह्मपरतया परत्वं निर्णेतुं शक्यते इत्येतं निरूपणाय अनेके सन्दर्भविशेषाः प्रदर्शिताः। तथा च समन्वयप्रतिज्ञायाः उपपादनमासीत् एतावत्पर्यन्तम्। उपपादनं जातम्। इदानीं समन्वयप्रतिज्ञा दृढीकृता इति मन्तव्यम्। इदानीम् अध्यायः उपसंह्रियते। समन्वयाध्यायस्य समाप्तिकालः आगतः खलु। तर्हि तत्र जन्माद्यधिकरणादेव पुनः इदानीम् आक्षेपः क्रियते। समन्वये प्रतिज्ञाते समन्वयविषयकः आक्षेपो नास्ति। इदानीं वेदान्तवाक्यानि तु अद्वितीये ब्रह्मणि समन्वितानि वर्तन्ते इति जातम्। आक्षेपसङ्गतिः इदानीं जन्माद्यधिकरणात् पुनः आक्षेपसङ्गतिः। यथा अभ्युदयहेतुत्वात् धर्मो जिज्ञास्यः एवं निःश्रेयसहेतुत्वात् ब्रह्म जिज्ञास्यमित्युक्तं। ब्रह्म च जन्माद्यस्य यतः इति लक्षितं। तच्च लक्षणं घटरुचकादीनां मृत्सुवर्णादिवत् प्रकृतित्वे कुलालसुवर्णकारादिवन् निमित्तत्वे च समानम् इत्यतः भवति विमर्शः इति। लक्षणं विमृश्यते। इदानीं ब्रह्मणः जगत्कारणत्वम् उक्तं। तच्च कारणत्वं कीदृशं? लोके द्विविधं कारणत्वं दृश्यते। उपादानकारणत्वं, निमित्तकारणत्वं च। प्रायेण असमवायिकारणमिति एकं कारणम् आरम्भवादिनामेव अपेक्षते। इदञ्च समवायिकारणस्थाने अस्माकम् उपादानकारणमिति व्यवहारः। उपादानकारणमिति साधारणशब्दः। असमवायिकारणमिति एकं तृतीयं किमर्थं तैरानीतम् इत्युक्ते आरम्भवादे एव तस्य अपेक्षा। अवयवद्वयं खलु समवायिकारणम्। अवयवद्वयसंयोगोऽपि अपेक्षते इति मत्वा सः संयोगः अवयवद्वयसंयोग एव समवायिकारणम्। अत्र अवयवैः यदा अवयवी आरभ्यते इति येषां वादः तेषां खलु सा अपेक्षा। यदा किञ्चित् परिणमते इत्युच्यते तदानीं संयोगस्य तत्र विवक्षा न भवति। तस्मात् असमवायिकारणम् इति तु नान्विष्यते। तद् वैशेषिकप्रक्रियायामेव अस्ति। तर्हि द्विविधं कारणं, निमित्तकारणम् उपादानकारणं च। तत्र द्वयमपि सम्भावयितुं शक्यते ब्रह्मणः। घटरुचकादीनां मृत्सुवर्णादिप्रकृतित्वे। सुवर्णादिवत् प्रकृतित्वं, प्रकृतित्वरूपम् कारणत्वं। घटस्य मृत्, रुचकस्य सुवर्णं यथा प्रकृतिर्भवति तद्वत् प्रपञ्चं प्रति प्रकृतित्वेन ब्रह्मणः कारणत्वम् इति वक्तुं शक्यते। अथवा कुलालसुवर्णकारादिवत् निमित्तत्वे च समानं कारणत्वं। कारणत्वं समानं। लक्षणं समानमिति अन्यत्। तच्च लक्षणं कारणत्वरूपं खलु लक्षणम्। अतः मया तथा उक्तं। लक्षणं कीदृशं? जगत्कारणत्वं खलु लक्षणं। कारणत्वं तावदेव। इदानीम् जगत्कारणत्वम् इति स्वीकर्तव्यं। जगत्कारणं ब्रह्म इत्येव खलु यथाश्रुतं प्रतीयते सूत्रात्। तच्च जगत्कारणत्वम्
अभिन्ननिमित्तोपादानत्वरूपम् इति तु अस्माभिः एतादृश अधिकरणसिद्धम् आदाय तत्र आनीयते तावदेव। सामान्यतः किं प्रतीयते इदानीम् आक्षेपः क्रियते खलु तदानीं सामान्यतः यत् प्रतीयते तदादाय आक्षेपः कर्तव्यः। जगत्कारणं ब्रह्म इत्युक्तं तावदेव। तच्च कारणत्वं निमित्तकारणं त्वं वा भवेत् उपादानकारणत्वं वा भवेत्। अतः भवति विमर्शः किमात्मकं पुनर्ब्रह्मणः कारणत्वं स्यादिति। तत्र निमित्तकारणमेव तत् केवलं तावत् केवलं स्यात् इति प्रतिभाति। सामान्ययुक्त्या परिशील्यमाने ब्रह्मणः निमित्तकारणत्वमेव वक्तव्यं न तु उपादानकारणत्वम् इति प्रतिभाति। कस्मात् ईक्षापूर्वककर्तृत्वश्रवणात् ईक्षापूर्वकं कर्तृत्वं ब्रह्मणः श्रूयते सर्वत्र वेदान्तेषु। ईक्षापूर्वकं हि ब्रह्मणः कर्तृत्वम् अवगम्यते स ईक्षाञ्चक्रे स प्राणमसृजत इत्यादि श्रुतिभ्यः। ईक्षापूर्वकं च कर्तृत्वं निमित्तकारणेष्वेव कुलालादिषु दृष्टं लोके यथा दृष्टं तथा कल्पनं कर्तव्यम्। एवं क्रमः वक्तव्यः। ईक्षाश्रयत्वं तु चेतनस्य वक्तव्यः। चेतनस्य निमित्तकारणत्वमेव। चेतनं तु द्रव्यान्तरं प्रति उपादानं न भवति। न्यायादिशास्त्रमर्यादया चेतनस्य आत्मनः द्रव्यान्तरनिरूपितम् उपादानत्वं नास्ति। तस्मात् ईक्षापूर्वकं कर्तृत्वं निमित्तकारणेष्वेव कुलालादिषु दृष्टम्। अनेककारकपूर्विका च क्रियाफलसिद्धिर्लोके दृष्टा। अनेककारकपूर्विका च क्रियाफलसिद्धिः। अनेकानि कारणानि अपेक्ष्यन्ते तत्पूर्विका क्रियाफलसिद्धिर्लोके दृष्टा। स च न्यायः आदिकर्तर्यपि युक्तः संक्रमयितुं। तत्र अनेककारकपूर्विका क्रियाफलसिद्धिर्लोके दृष्टा किमर्थं लिखितम् इत्युक्ते ईक्षापूर्वककर्तृत्वं कस्यचित् चेतनस्य अपेक्ष्यते। किमर्थम् अनेकानि कारकाणि संयोजनीयानि खलु। एवं कारकाणि यस्य कारकस्य यत्र विनियोगः तस्य बुद्धिपूर्वकं संयोजयिता कश्चित् अपेक्षते। अन्यथा कारकाणि एवं विषगलितानि स्थापितानि चेत् कार्यं न सिद्ध्यति। कार्यसिद्ध्यर्थम् अनेकेषां कारकाणाम् उचितः सम्बन्धः उचितः व्यापारः कल्पनीयः। तदर्थं कश्चित् बुद्धिपूर्वकारी अपेक्षते। स च निमित्तकारणमिति लोके प्रसिद्धम्। अत एव ईक्षापूर्वकं कर्तृत्वम् इति बुद्धिपूर्वकं व्यापारवान् कश्चित् वर्तते इत्यवश्यं वक्तव्यम्। तथा च स च न्यायः आदिकर्तर्यपि युक्तः संक्रमयितुम्। एवञ्च आदिकर्ता अपि तर्हि किं करोति अनेकानि उपादानानि एवम् उपादानं स्वभिन्नमेव किञ्चित् आदाय कारकाणि आदाय बुद्धिपूर्वकं तेषां परस्परसंयोजनं कृत्वा कार्यं रचयति इति लोके यथा दृष्टं कुलालादिषु तथैव आदिकर्तर्यपि योजनीयम्। ईश्वरत्वप्रसिद्धेश्च ईश्वरः इति आदिकर्ता प्रसिद्धः। ईश्वर इति शब्देन व्यवह्रियमाणः अस्ति। जगतः आदिकर्ता ईश्वरः इति शब्देन व्यवह्रियते। एवम् ईश्वरत्वप्रसिद्धिः। ईश्वराणां हि राजवैवस्वतादीनां निमित्तकारणत्वमेव केवलं प्रतीयते। नियामकः इत्यर्थः ईश्वरशब्दस्य नियामकतावान्। नियामकाः लोके किं कुर्वन्ति नियमनं कुर्वन्ति तावदेव। ते न उपादानकारणं भवन्ति स्वयं च कार्यं न भवन्ति। कार्यं प्रति उपादानभूतं न भवति। ईश्वराणां द्रव्यान्तरं प्रति उपादानत्वं न दृष्टं किन्तु सुखादीनां प्रति गुणान् प्रति उपादानत्वं तदस्तु परन्तु निरूपितं निमित्तत्वं तन्निरूपितं उपादानत्वं आं तद् नास्ति खलु। द्रव्यान्तरं प्रत्येव अपेक्ष्यते। इदानीं द्रव्यं प्रत्येव उपादानम् अस्माभिः इदानीम् अपेक्ष्यते। अतः तद् नास्ति तदेव नाम जगत् इत्युक्तौ सुखादयः अपि तत्र अन्तर्भवन्ति परन्तु द्रव्यस्य उपादानत्वं प्रथमतः वक्तव्यं खलु। गुणमात्रं प्रति उपादानमिति कृत्वा किं प्रयोजनं तत्र। तदपि केचन आत्मविशेषगुणाः तान् प्रत्येव उपादानत्वम् आत्मनो वक्तव्यं। बाह्याः ये गुणाः तेषाम् उपादानं न भवति आत्मा। बाह्यस्य जगतः उपादानं किमिति किल इदानीं चर्चा। तदानीम् आत्मा चेतनापेक्षया अन्ये एव। ईश्वरस्य इच्छा वर्तते एवं ईश्वरः निमित्तमपि भवति। अभिन्ननिमित्तोपादानत्वम् ईश्वरे दृष्टं नाम गुणं प्रति। सत्यं भोः तत्रैव दृष्टं परन्तु अन्यत्र न दृष्टम्। अन्यत्र अपेक्षते इदानीं। तस्मात् पुनः शङ्का भवत्येव
यतोहि गुणं प्रति उपादानत्वं वक्तुं परिणामादिकं नापेक्ष्यते परन्तु द्रव्यं प्रति उपादानत्वं वक्तव्यं चेत् परिणामादिकम् अवयव अन्यथा भावादिकम् अपेक्षते इति कृत्वा स्वरूपप्रत्युत्यापत्तिः भवति एवं खलु तस्मात् द्रव्यं प्रति उपादानत्वं न वक्तुं शक्यते इति विशिष्य ईश्वरस्य ग्रहणे नैयायिकानां पक्षम् आदाय पश्यामश्चेत् गुणं प्रत्यपि उपादानत्वं नास्ति यतोहि ईश्वरस्य ये गुणाः ज्ञानेच्छाकृतयः ते नित्याः कार्यत्वमेव नास्ति एवं जीवमादाय दृष्टान्तः कर्तुं शक्यते जीवस्य तु अनित्यगुणवत्वम् अस्ति इति कृत्वा तान् गुणान् प्रति तस्य उपादानत्वं वर्तते समवायिकारणत्वं वर्तते इति भवतु परन्तु ईश्वरस्य विशिष्य न वक्तुं शक्यते ईश्वराणां हि राजवैवस्वतादीनां निमित्तकारणत्वमेव केवलं प्रतीयते तद्वत् परमेश्वरस्यापि निमित्तकारणत्वमेव युक्तं प्रतिपत्तुं कार्यञ्च इदं जगत् सावयवम् अचेतनम् अशुद्धं च दृश्यते कारणेनापि तस्य तादृशेनैव भवितव्यं केन उपादानकारणेन तादृशेनैव भवितव्यं जडेन भवितव्यं कार्यकारणयोः सारूप्यदर्शनात् ब्रह्म च नैवं लक्षणम् अवगम्यते निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनम् इत्यादि श्रुतिभ्यः पारिशेष्यात् अत्र तर्हि किं जातं परिशेषन्यायः आगतः ब्रह्मणः उपादानत्वं वक्तुं न शक्यते इति स्थिते ब्रह्मणः निमित्तकारणत्वमात्रम् इति स्थिरीकृत्य अन्यदुपादानकारणम् अशुद्ध्यादिगुणकं स्मृतिसिद्धम् अभ्युपगन्तव्यं पुनः अचेतनप्रधानवादी अचेतनप्रधानस्यैव उपादानत्वमस्तु इति स्थापयितुमिच्छति ब्रह्मकारणत्वश्रुतेर्निमित्तत्वमात्रे पर्यवसानादिति ब्रह्मकारणत्वं निमित्तकारणत्वमात्राभिप्रायेण इति च व्याख्यायताम् स्मृतिप्रसिद्धम् अभ्युपगन्तव्यम् इत्युक्ते सांख्यस्मृति श्रुतिप्रसिद्धं यत् कारणत्वं श्रुतिस्तु केवलं प्रपञ्चस्य निमित्तकारणं परमात्मा इति वदति उपादानकारणविषये श्रुतिः किमपि न वदति इति स्वीकर्तव्यं ब्रह्मणः यत् कारणत्वम् उक्तं तन् निमित्तकारणत्वाभिप्रायेण श्रुत्या उक्तं तर्हि श्रुतेरभिप्रायकः उपादानकारणं किम् इति युष्माभिरेव स्वयमेव अन्वेष्टव्यम् इत्यभिप्रायः तर्हि स्मृतिप्रसिद्धं गृह्णीमः स्मृतिकारस्तु युक्त्या कल्पिता स्मृतिः सा स्मृतिः नाम मन्वादिस्मृतिवत् अदृष्टपरा नास्ति स्मृतिर्नाम तस्य किञ्चित् मूलान्तरम् अपेक्षते इत्येव या या स्मृतिः सा श्रुतिमूला इति नियमो नास्ति ज्ञायते खलु आर्षं वचनं सर्वं स्मृतिः इत्यनेन गृह्यते तत्र स्मृतौ श्रुतिमूलिकाः अपि स्मृतयः भवन्ति युक्तिमूलिकाः अपि स्मृतयः भवन्ति अनुभवमूलिकाः अपि स्मृतयः भवन्ति सर्वं भवति परन्तु श्रुतिविरोधे सति प्रामाण्यं नास्ति मास्तु श्रुतिविरोधो विनापि आयुर्वेदस्मृतिरस्ति आर्षं वचनं भवति तत्सर्वं श्रुतिमूलकमिति न वक्तव्यं श्रुतौ आयुर्वेदे यः तत्र कार्यकारणभावः औषधानाम् उक्तः तेषां यः कार्यकारणभावः तत्प्रतिपादकं किञ्चित् श्रुतिवचनम् अस्ति इति अभ्यूहः न कर्तुं शक्यते कुतः युक्त्यापि अन्वयव्यतिरेकाभ्यामपि तत्र उक्तस्य कार्यकारणभावस्य निरूपणसम्भवात् इति स्पष्टीकृतं कौस्तुभकारैः स्मृत्यधिकरणे मीमांसायां तावता श्रुतिं नास्ति इति निश्चयः भवति वा भवति नापेक्ष्यते इति निश्चयो भवति अस्ति इति निश्चयो न भवति अस्ति इत्यत्र प्रमाणाभावे अस्ति इति वक्तुं न शक्यते खलु परन्तु तत्र संहितासु नाम इदानीं स्मृतेः प्रामाण्यं श्रुतिमूलकत्वादेव स्वीकर्तव्यम् नास्ति एवं नास्ति इत्येव मया उक्तम् इदानीं या या स्मृतिः सा श्रुतिमूला इति व्याप्तेरनङ्गीकारात् स्पष्टं या या स्मृतिः सा किञ्चिन्मूलिका इत्येव नियमः सा असति बाधके सन्मूलिका इति भवति भवताम् अन्वादिस्मृतिमादाय न वक्तव्यं तत्र अदृष्टपरा सा अदृष्टार्थं यदा कर्माणि विधत्ते तदानीम् अवश्यम् अदृष्टांशे श्रुतिरेव प्रमाणमिति कृत्वा आनुपूर्व्यन्तरेण श्रुत्यर्थ एव अनुद्यते एवं तत्रापि मध्ये युक्तिकल्पिताः अंशाः भवन्ति तत् प्रबलयुक्त्यन्तरविरोधे उपेक्ष्यते इत्येव उक्तं तत्रापि मध्ये मन्वादिस्मृतौ अपि मध्ये युक्तिसिद्धाः अंशाः भवन्ति केवलयुक्तिसिद्धाः अंशाः यदा भवन्ति
तदानीं प्रबलश्रुत्यन्तरविरोधे उपेक्ष्यते इत्येव प्रबलयुक्त्यन्तरविरोधेपि उपेक्षितुं शक्यते इत्येव उक्तम् अत एव स्मृतौ इदं ज्ञायते वा स्मृतौ यदा काचन युक्तिरुच्यते तदा सा स्मृतिः दुर्बला भवति श्रुतितात्पर्यनिर्णयकाले वयं कथं वदामः युक्तिसहकृतश्रुतिः युक्ति असहकृतश्रुत्यपेक्षया बलीयसी इति निर्णयं कुर्मः खलु अपाम सोमम् अमृता भूमा इति युक्ति असहकृतश्रुतिः तद्यथा इह कर्मणो तद्यथा इह पुण्यचितो लोकः क्षीयते इति तु युक्तिसहकृता श्रुतिः युक्तिसहकृता श्रुतिः युक्ति असहकृतश्रुत्यपेक्षया प्रबला इति निर्णयं कुर्मः इदं विपरीतं स्मृतितात्पर्यनिर्णयस्थले स्मृतिस्तु यदा मन्वादिः मन्वादयः ऋषयः यदा किञ्चित् युक्तिमुक्त्वा किञ्चित् उपदिशति इति मन्यताम् यदा युक्तिम् अनुक्त्वा किञ्चित् उपदिशति तत्र युक्तिम् अनुक्त्वा उपदिष्टस्य प्राबल्यं कुतः युक्तिम् उक्त्वा यदा उपदिशति तदा सा युक्तिमूलिका इति प्रतीयते यदा एवमेव उपदिशति तर्हि केवलम् अदृष्टार्थं श्रुतिसिद्धं तथैव उपदिष्टुं शक्यते श्रुतिसिद्धत्वं गमयति ज्ञातव्यं तर्हि स्मृतिकारः यदि युक्तिं वदति तर्हि तस्य दौर्बल्यमायाति इत्युक्ते अप्रामाणिकं भवति इति न प्रबलश्रुत्यन्तरविरोधे युक्ति असहकृतस्मृतिविरोधे युक्तिसहकृतस्मृतिः दुर्बलीक्रियते एवं न्यायाः भवन्ति निरूपणक्रमः एवं भवति तस्मात् या स्मृतिः स्मृतिशब्देन आर्षं वचनं सर्वं गृह्यते सर्वम् आर्षं वचनम् इदानीं पक्षीकृत्य विचारश्चेत् या स्मृतिः सा किञ्चिन्मूला इत्येव व्याप्तिः किञ्चिन्मूला तच्च मूलम् असतिबाधके प्रामाणिकं मूलं वक्तव्यम् असतिबाधके सन्मूलत्वं प्रमाणमूलकत्वं प्रमाणसिद्धं किञ्चित् आदाय स्मृतिः विरच्यते इत्येव सतिबाधके तु भ्रममूलकत्वं भ्रममूलिका अपि स्मृतयो भवन्ति रागद्वेषादिमूलयोपि कदाचित् भवन्ति न भवन्ति इति न परन्तु तत् झटिति न वक्तव्यं तत्र प्रबलविरोधे सति वक्तव्यं प्रक्षिप्तमपि वाक्यं भवितुमर्हति सर्वं चिन्तितं प्राचीनैरेव तत्सर्वं भवति तर्हि कथं परीक्ष्यते स्मृतिः इत्युक्ते एवमेव सन्मूलकत्वं वक्तव्यं तावदेव तत्र यः अन्वयव्यतिरेकाभ्यामपि ग्रहीतुं शक्यः विषयः इदम् औषधं विरेचनकारणम् इति उच्यते चेत् तदा औषधं पीयते विरेचनं जायते इति लोके अनुभवसिद्धं चेत् तत् श्रुत्या उपदेष्टमिति नास्ति कुतः श्रुतिस्तु तदर्थं नोपविष्टा श्रुतिः तदर्थं नोपविशति खलु मानान्तरेण असिद्धं खलु श्रुत्या तात्पर्येण उपदेष्टव्यम् अन्ततो गत्वा स्यादपि कदाचित् अर्थवादसिद्धत्वं तर्हि तत्र तात्पर्यं नास्ति इत्येव तात्पर्यवत्या श्रुत्या उपदेष्टव्यम् इत्यस्ति वा अनेन औषधेन विरेचनं कर्तव्यमिति न वक्तव्यं लोकसिद्धं तत् एवञ्च न्यायसिद्धे अंशे अन्वयव्यतिरेकाभ्यामपि ग्रहीतुं शक्यः अंशः यदा ऋषिणा उपदिश्यते सः अन्वयव्यतिरेकसिद्धः इत्येव वक्तुं शक्यते एतावता अप्रमाणं जातमिति न श्रुतिसिद्धत्वमिति न वक्तव्यं तन्मूलकं तत्प्रतिपादकं किञ्चित् वचनं कुत्रापि शाखायां स्यात् इत्यन्वेष्टव्यम् इति नास्ति तादृशस्थले स्मृतिः श्रुतिकल्पिका न भवति इदं किमर्थमुक्तं किमर्थमिदं सर्वमुक्तं मानान्तरविरोधे सत्येव स्मृतेः अप्रामाण्यम् इति उक्तं खलु वैसर्जनहोमीयं वा तथा ध्वर्यवेदः स्मृतेः अप्रामाण्यं स्वीक्रियते तत्र किं श्रुतिविरोधः अस्ति वा तदेव वैसर्जनहोमीयं वासः अध्वर्युपरिगृह्णाति इत्यत्र भाष्यकारैः तथा उक्तं वार्तिककारमतं भाष्यकारमतं च भिन्नं तत्र विरोधाधिकरणे इदं द्वितीयं वर्णकं पूर्वमीमांसायां तत्र किं भवति भाष्यकारैः किमुक्तम् इत्युक्ते वैसर्जनहोमीयं वासः अध्वर्युपरिगृह्णाति इत्यस्य रागमूलकत्वम् अपि सम्भाव्यते वैसर्जनहोमस्य सत्यं सत्यम् अतएव रागमूलकत्वं सम्भाव्यते खलु तर्हि श्रुतिकल्पनं प्रतिबध्यते इत्येव यदि इयं एतत्परा काचन श्रुतिर्न स्यात् तर्हि इयं स्मृतिरपि न स्यात् इति वक्तुं न शक्यते वैसर्जनहोमे उपयुक्तं यद् वासः तद् अध्वर्योः कृते दातव्यम् इत्युच्यते कदाचित् अध्वर्योः तत्र वस्त्रलोभो भवति तद्वशात् प्रवृत्तम् इत्यपि स्यात् इति सम्भावनायां सत्यां सम्भावना एव निर्णयस्तु न अध्वर्योः रागवशात्
इयं स्मृतिः प्रणीता इति सम्भाव्यते इति कृत्वा रागमूलकत्वं यत्र सम्भाव्यते तत्र रागमूलकत्वेनापि उपपत्तिसम्भवे श्रुतिमूलकत्वं न कल्पनीयम् इति भाष्यकारैः उक्तं परन्तु इदम् असङ्गतम् इति वार्तिकाराः लिखन्ति एवं यदि मध्ये मध्ये रागादिमूलकमपि वचनमस्ति इत्येवम् आपाद्येत एतावता वैसर्जनहोमियं तत् अप्रमाणमिति भाष्यकारैः नोक्तं परन्तु निष्कम्पं श्रुतिकल्पनं तत्र न कर्तुं शक्यते इति यत्र रागमूलकत्वमपि सम्भाव्यते तत्र श्रुतिमूलकत्वकल्पनम् अस्माभिः अन्यत्र यथा क्रियते निष्कम्पं श्रुतिमूलकत्वं न कल्पयितुं शक्यते इति श्रुतिमूलकत्वकल्पनम् ईषत् तत्र प्रतिबध्यते इत्युक्तं प्रतिबद्धं तिष्ठति इत्युक्तम् एतद् असङ्गतं रागमूलकत्वसम्भावनामात्रेण एवं न वक्तव्यम् इत्युक्तं तत्र कुमारलभट्टैः तथा उक्तं तत् परन्तु सः न्यायः समीचीनः यत्र रागमूलकत्वनिर्णयो भवति तत्र श्रुतिमूलकत्वं न कल्पनीयमित्येव अत्र तु निर्णयो न भवति नास्ति चेत् नास्तु तावदेव परन्तु तया दृष्ट्या परीक्षणीयं यत्र तु विकल्पो वर्तते तादृशस्थले यदा मूलं सन्दिग्धं भवति तर्हि तन्नानुष्ठेयं यावत्पर्यन्तं मूलं न दृश्यते तावत्पर्यन्तं नानुष्ठेयम् इत्युक्तं वार्तिककारैः पक्षद्वयमस्ति कश्चित् पक्षः सन्दिग्धः पक्षान्तरमनुष्ठीयतां तच्च श्रुतिमूलकम् इति लभ्यते अस्तु सः तत्रत्य विचारः स्मृतिप्रसिद्धम् अभ्युपगन्तव्यम् एवं मया इदानीं यद्यदुक्तं तद् अनुपयुक्तं न अग्रे द्वितीयाध्यायस्य आरम्भे एतत् सम्बन्धी एव विचारः स्मृत्यधिकरणम् इत्येव आरम्भः स्मृत्यधिकरणम् तदानीं तस्य अधिकरणस्य निरूपणकाले इदं स्मर्तव्यम् इदानीं यद्यदुक्तं स्मर्तव्यम् एवञ्च स्मृतिप्रसिद्धम् अभ्युपगन्तव्यं स्मृतिश्च न्यायमूला स्मृतिः कपिलस्य स्मृतिः न्यायमूला वर्तते न्यायमूला इत्यस्य श्रुतिविरुद्धा इत्यर्थो न न्यायमूला स्मृतिः श्रुत्याप्यनुगृह्यते इति तस्य मतं तादृशी या साङ्ख्यस्मृतिः तस्यां स्मृतौ सिद्धं यत् जगत्कारणम् उपादानकारणं तत् श्रुतिरनुमन्यते तस्मात् श्रुतिविरोधं च परिहृत्य स्वीकुर्मः इति पुनः सः प्रत्यवतिष्ठते श्रुतिविरोधस्तु अस्माभिः बहुधा प्रदर्शितः तेनैव सः खण्डनीयश्च अत्रापि तर्हि पुनः किमर्थम् आनीयते इत्युक्ते तथापि भवद्भिः यद्यपि तत्र अनेकत्र श्रुतिविरोधो वर्तते इत्युक्तं परन्तु तां सर्वामपि श्रुतिं औपचारिकीं स्वीकृत्यापि यत्र यत्र भवता श्रुतिविरोधो वर्तते इति प्रदर्शितं साङ्ख्यमतं नानुसर्तव्यं श्रुतिविरोधो वर्तते अशब्दं हि तत् अस्तु तत् सर्वोपि शब्दः तत्र औपचारिकः इति स्वीकृत्यापि अचेतनप्रधानस्य जगदुपादानत्वं परं वक्तव्यमेव कुतः चेतनस्य परिणामासम्भवात् इत्येव चेतनस्य परिणामे स्वीकृते मोक्षसिद्धान्त एव विहन्येत तस्यापि कूटस्थनित्यत्वं त्वयापि उपपादयितुं न शक्यते तस्मात् आत्मनः कूटस्थनित्यत्व उपपादन अन्यथानुपपत्यापि तस्य उपादानत्वं परित्यज्य अन्यस्यैव कस्यचित् अस्मदभिमतस्य वक्तव्यम् इदानीम् औपचारिकत्वं स्वीकृत्यापि इति नापेक्षते खलु यतोहि यत्र यत्र ईक्षणं प्रतिपाद्यते तत्र सर्वत्रापि निमित्तकारणम् एव प्रतिपाद्यते आं सत्यम् इति साङ्ख्यिकदेशी पूर्वपक्षी अवश्यं सत्यम् ईक्षणादिकं यत्र निमित्तकारणम् इत्यभिप्रायेण परमात्मा प्रतिपाद्यते उपादानं तु नैव प्रतिपादितं न प्रतिपादितं अस्मत् निरूपितं प्रधानं स्वीकृतं मया तत्र नोक्तं कुत्रचित् उपादानत्वपरं यद् वचनं सिद्धान्ती प्रदर्शयेत् तत्र औपचारिकत्वं वक्तव्यं तावदेव उपादानपरं पराण्यपि वचनानि सन्ति इति यदा उच्यते तत्र अन्या गतिः कल्पनीया तदैक्षता इत्यादि स्थले तु निमित्तकारणत्वमेव निरूपितम् इति इदानीं पूर्वपक्षी कृतम् एवं पूर्वपक्षी क्रियते यत्त्रयन्त्यभिसंविशन्ति इति तत्र औपचारिकत्वं लयार्थार्थं तत्र औपचारिकत्वं वक्तव्यम् एवम् उपादानत्वे यत्किञ्चित् गमकं भवता प्रदर्श्यते तत्सर्वम् औपचारिकमिति वक्तव्यं नो चेत् कः दोषः कूटस्थनित्यत्वभङ्गः आत्मनः इति मत्वा पृच्छति
अस्माभिश्च किं कर्तव्यं कूटस्थनित्यत्वभङ्गोऽपि यथा न स्यात् तथा वक्तव्यं चेत् अन्या कापि गतिर्नास्ति जगन्मिथ्यात्वसिद्धान्तः अभ्युपेयः मिथ्यात्वसिद्धान्तं स्वीकृत्य विवर्तोपादानत्वम् अत्र विवक्षितम् इति यदि उच्यते तर्हि उपादानत्वं च निरूप्यते कूटस्थनित्यत्वभङ्गश्च न क्रियते एवञ्च कूटस्थनित्यत्वभङ्गम् अकृत्वैव यथा उपादानत्वं वक्तव्यं श्रुतेश्च औपचारिकत्वं वारणीयं तथा यत्नः कर्तव्यः इति वक्तुम् अत्र सिद्धान्तः क्रियते अस्तु श्वः समापयिष्यामः यथा अद्य उच्यते चेदपि समापनं न भवति तस्मात् श्वः समापयिष्यामः अध्यायम् शन्नो मित्रस्य